ఎక్కడ పెట్టినా ఇలా ఎగిరిపోతాయి. అంతరాయ తిమిరోపశాంతయే శాంతపావనమచింత్య వైభవం తం నరం వపుషి కుంజరం ముఖే మన్మహే కిమపి తుందిలం మహః. సంస్కృత భారతీ విశ్వసభ్యేభ్యः सर्वेभ्यः अपि प्रणामाः. अद्य वयं संस्कृतभारती व्याख्यानमालायां छन्दश्शास्त्रम् अधिकृत्य किञ्चित् ज्ञातुं प्रयत्नं कुर्मः. छन्दश्शास्त्रं वेदस्य सहायभूतेषु षडङ्गेषु अन्यतमं. तस्य विषये अमरकोशे तथैव वृद्धवासिष्ठसंहितायाम् इतरग्रन्थेषु कथ्यमानप्रकारेण नैके विषयाः प्रोक्ताः सन्ति. शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं तथा कल्पश्चेति षडङ्गानि वेदस्याहुर्मनीषिणः इति अमरकोशे प्रथमकाण्डे वाग्वर्गे व्याख्याने प्रोक्तः विषयः अयम्. अत्रोक्तक्रमेण प्रमाणवचनमिदं समर्थयति छन्दः वेदस्य षट्सु अङ्गेषु अन्यतमम् इति. एतस्य वेदाङ्गत्वम् एतेन वाक्येनैव निरूप्यते. अथ एतानि षट्शास्त्राणि वेदस्य किं किम् अङ्गत्वं भजन्ते इत्यत्र वृद्धवसिष्ठसंहितायां पाणिनीयशिक्षायां च श्लोकद्वयं वर्तते. छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽध पठ्यते शिक्षाग्राणं तु वेदस्य मुखं व्याकरणं स्मृतं ज्योतिषामयनं चक्षुः निरुक्तं श्रोत्रमुच्यते तस्मात् साङ्गमधीत्यैव ब्रह्मलोके महीयते इति पाणिन्याचार्येण पाणिनीयशिक्षायां प्रोक्तमिदं वचनम्. एतद्वचनम् आधारीकृत्य तत्र वेदपुरुषस्य षडङ्गानि एतादृशानि भवन्ति. छन्दः पादौ तु वेदस्य गमननिरूपकं शास्त्रं छन्दश्शास्त्रम् इति वक्तुं तत्र छन्दः पादौ तु वेदस्य इत्युक्तं. तथैव हस्तौ कल्पोऽध कथ्यते. हस्तद्वयं किम् इति चेत् कल्पशास्त्रम् इति कथयन्ति. अनन्तरं शिक्षाघ्राणं तु वेदस्य घ्राणस्थानीयकं भवति शिक्षा इति. ततः परं मुखं व्याकरणं स्मृतं. व्याकरणं मुखमिति कथ्यते. ततः परं ज्योतिषामयनं चक्षुः. तत्र नेत्रसदृशं भवति ज्योतिषशास्त्रं वेदानाम् इति. निरुक्तं श्रोत्रमुच्यते. निरुक्तं श्रोत्रस्थानीयमिति. तस्मात् साङ्गमधीत्यैव एतानां षडङ्गानां ज्ञानेनैव तत्र वेदस्य अवगतिर्भवति, नो चेत् न भविष्यति इति अत्र उपदेशः अस्ति. तथैव वृद्धवसिष्ठसंहितायां विद्यमानप्रमाणवाक्यम् एवं वर्तते. छन्दः पादौ शब्दशास्त्रं च वक्त्रं कल्पः पाणी ज्योतिषं चक्षुषी च शिक्षाघ्राणं श्रोत्रमुक्तं निरुक्तं वेदस्याङ्गान्याहुरेतानि षट्या इति. अतः अनेन प्रकारेण तत्र छन्दश्शास्त्रस्य वेदाङ्गत्वं निरूपयद्भिः श्लोकैः तस्य प्राशस्त्यं स्थानं प्रशस्तं स्थानं कीदृशं तस्य प्राशस्त्यं कीदृशमिति विज्ञाय इदानीं छन्दश्शास्त्रे विद्यमान
भेदाः ये वर्तन्ते तेषां विषये किञ्चित् ज्ञातुं प्रयत्नं कुर्मः। तत्र छन्दश्शास्त्रं वैदिकं लौकिकञ्च इति द्विधा वर्तते। अत्र विविधे छन्दश्शास्त्रे तत्र छन्दश्शब्दस्य व्युत्पत्तिः कथमित्यत्र अस्माकं विविधग्रन्थेषु चतुर्भ्यः धातुभ्यः छन्दश्शब्दस्य तावत् निष्पत्तिं सम्पादयितुं तत्र प्रयोगः क्रियते। छन्द आह्लादने दीप्तौ च इति एकः धातुः वर्तते। तस्मात् छन्दश्शब्दस्य निष्पत्तिं तत्र इच्छन्ति केचन पंडिताः। छद आच्छादने इति तत्र दशगणेषु प्रथमगणे 150-800तम धातुः अयं। तस्मादपि आच्छादनत्वात् छन्दः इत्यर्थे तत्र केचन स्वीकुर्वन्ति। अनन्तरं दशमगणे 88-300तम धातोः छद आवरणे इति अर्थे छन्दश्शब्दस्य निष्पत्तिं केचन इच्छन्ति। तथैव छन्द आह्लादने संवरणे च इति कश्चन धातुः वर्तते। दशमगणे तावत् तत्र 7-सप्तत्यधिक-200तम धातुः अयं। तस्मात् धातोरपि छन्दश्शब्दस्य निष्पत्तिं ते इच्छन्ति। अतः एवं प्रकारेण तत्र चतुर्भ्यः धातुभ्यः अत्र छन्दश्शब्दस्य निष्पत्तिं ते इच्छन्ति। अनन्तरं एतेषां प्रयोगं के कथमिच्छन्ति इत्यत्र प्रमाणानि एवं वर्तन्ते। यास्कस्य मते तावत् यास्कः निरुक्तकारः, तस्य मते छन्दश्शब्दविषये छन्दश्छादनात् इति प्रयोगः वर्तते। अतः अस्य मते शब्दोऽयं छद आच्छादने इति भ्वादिगणे 150-800तम धातोः तत्र अस्य शब्दस्य निष्पत्तिं सः इच्छति। तथैव दैवतब्राह्मणे सायणाचार्यस्य मते तत्र छन्दांसि छन्दयति इति वा इति दैवतब्राह्मणवाक्यं। तथैव सायणाचार्यमतमपि तत्र तस्य भाष्ये एवं वर्तते, छादयति। तथैव ऋग्यतभावान् इति अस्मात् छन्दश्शब्दः इति तत्र दैवतब्राह्मणे उक्तं। सायणाचार्यस्यापि मतमिदमेव। अत्र सुरादिगणगतः छन्द आह्लादने संवरणे इति धातुः स्वीकृतः। अस्मिन्नेव प्रसङ्गे सायणेन छादयन्तिः वा एनं जपितारं छन्दांसि पापेभ्यः इति अर्थोऽपि तत्र स्वीकृतः। तत्र छद आवरणे इति चुरादिगणे 88-300तम धातोः तत्र अनेन सायणाचार्येण अयमर्थः न्यरूपि। अनन्तरं हर्षटस्य मतं वर्तते। हर्षटः जयदेवछन्दः इति प्रसिद्धछन्दोग्रन्थः कश्चन वर्तते। तस्य ग्रन्थस्य उपरि व्याख्याकारः हर्षटः। हर्षटपण्डितेन छन्दश्शब्दः छन्दति ह्लादं करोति दीप्यते वा श्रव्यतया इति छन्दः इत्युक्तम्। अस्य मते शब्दोऽयं छदि आच्छादने दीप्तौ च इति धातोः निष्पन्नं। तत्र भ्वादिगणे तत्र 68तमात् धातोः अस्य निष्पत्तिः तेन कृता। एवमेव छन्दश्शब्दस्य विविधानि निर्वचनानि एवं वर्तन्ते। तत्र छन्दश्शब्देन यदक्षरपरिमाणं तच्छन्दः। छन्दो अक्षरसङ्ख्यावच्छेदकं मात्राक्षरनेतावाच्छन्दः। छन्दश्शब्दो वृत्ताधारवचनः अक्षरकोशात्मकत्वात्। छन्दश्शब्देन अक्षरसङ्ख्यावच्छेदो अत्राभिधीयते। यस्माच्चच्छादिता देवाः छन्दोभिर्मृत्युभीरवः छन्दसां तेन छन्दस्त्वं ख्यायते वेदवादिभिः इत्यादि प्रयोगाः वर्तन्ते। तत्र यदक्षरपरिमाणं तच्छन्दः इति प्रयोगः केन कृतः इति वयं ज्ञातुं प्रयत्नं कुर्मः। इदानीं कात्यायनकृतायां ऋग्वेदसर्वानिक्रमणिकायां विद्यमानं लक्षणमिदम्। एतदनुसारम् अक्षराणां साङ्ख्यिकपरिमाणम् एव
यत्र प्राधान्यं तदेव छन्दः इति। एतत् वैदिकछन्दसां निरूपणार्थमेव उद्दिष्टं। यतः छन्दांसि त्रिविधानि वर्तन्ते, अक्षरछन्दांसि, गणछन्दांसि, तथैव मात्राछन्दांसि। गणछन्दसां मात्राछन्दसां प्रयोगः लोके वर्तते, अक्षरछन्दसां प्रयोगस्तु केवलं वेदेष्वेव वर्तते। अतः तत्र पादे विद्यमानानाम् अक्षराणामेव तत्र प्राधान्यं भवति, न तु तेषु अक्षरेषु तस्मिन् पादे विद्यमानानाम् अक्षराणां गुरुत्वं वा लघुत्वं वा मात्राकालप्रमाणं वा एतेषां सर्वेषामपि तत्र गणनं न भवति। केवलं पादे कति अक्षराणि इति तत्र गणनम् आधारीकृत्य कस्मिन् छन्दसि सः पादः तत्र बद्धः इति ज्ञातुं शक्यते। अतस्तावत् तत्र यदक्षरपरिमाणं तच्छन्दः इति केवलं वैदिकछन्दसां व्यवहारनिरूपणार्थं स्वीकृतः इति ज्ञेयः। अनन्तरं छन्दो अक्षरसङ्ख्यावच्छेदकम् इति तावत् द्वितीयः। अथर्ववेदीय सर्वानिक्रमणिकायां प्रोक्तमिदम्। एतदपि वैदिकछन्दोविषयकमेव। अत्रापि मन्त्रपदगतानाम् अक्षराणां संख्याम् आधारीकृत्येव छन्दोनिर्देशः भवति। यथा 24 अक्षरा गायत्री, 32 अक्षरा अनुष्ठुप् इत्यादिषु मन्त्रेषु तत्र विद्यमानानां विविध अक्षराणां संख्यायाः एव प्राधान्यं भवति। अतः तत्र अथर्ववेदीयलक्षणे अपि तावत् केवलं वैदिकछन्दसां गणनार्थमेव तत्र उपयोगः कृतः। अनन्तरं मात्राक्षरसङ्ख्यानेतावाच्छन्दः इति वाक्यमिदं पिङ्गळनागस्य छन्दशास्त्रस्य उपरि विद्यमान भूमिकाया वर्तते, तस्यां भूमिकायां प्रोक्तं वाक्यमिदम्। एतल्लक्षणानुसारं या वाक् मात्राभिः अक्षरसङ्ख्यया च नेता भवति सैव छन्दः इति गृह्यते। अतो अत्र वैदिकलौकिकछन्दसोः द्वयोरपि अन्तर्भावः ग्रन्थकर्तुः अभीष्टविषयः भवति इति ज्ञेयः। अनन्तरं छन्दश्शब्दो वृत्ताधारवचनः अक्षरकोशात्मकत्वात् इति तत्र प्रयोगः अस्ति। वाक्यमिदं जयदेवछन्दः इति जयदेवकृतस्य छन्दोग्रन्थस्य व्याख्याकारेण हर्षणपण्डितेन प्रोक्तम्। अनेन वचनेन अक्षरकोशात्मकः छन्दश्शब्दः समस्तवृत्तानाम् आधारभूतः इति अभिप्रायः प्रतीयते। लक्षणमिदं मुख्यतया लौकिकछन्दसां ग्राहकं भवति। तथैव छन्दश्शब्देन अक्षरसङ्ख्यावच्छेदः अत्र अभिधीयते इति लक्षणान्तरं लभ्यते। अत्र विद्यमानेन लक्षणेन पिङ्गळछन्दशास्त्रस्य व्याख्याकारेण हलायुधेन प्रोक्ते अस्मिन् तत्र किं निगदितम् इति चेत् एतदपि अथर्ववेदीय सर्वानिक्रमणिकागतम् अर्थमेव तत्र सम्भावयति। अतः केवलम् अक्षरसङ्ख्यानां गणनमेव प्रधानमिति कथनेन एतत् अस्माकं वैदिकछन्दसामेव समर्थकम् एतत् लक्षणम् इति ज्ञातुं शक्यते। ततः उपनिदानसूत्रमिति गर्गमहर्षिकृतम् एकं तत्र सूत्रं वर्तते, सामवेदीयसूत्रं तत्। तस्मिन् सूत्रे तावत् अति आसक्तिकरविषयः एकः वर्तते। यस्माच्च छादिता देवाः छन्दोभिर्मृत्युभिरवः छन्दसां तेन छन्दस्त्वं ख्यायते वेदवादिभिः इति। तत्रोक्तक्रमेण कदाचित् देवाः असुरेभ्यः मृत्योश्च आत्मरक्षणार्थं लोके धावन्तः कदाचित् तत्र छन्दसां साहाय्यं स्वीकृतवन्तः। यदा ते छन्दसां साहाय्यं स्वीचक्रुः तदानीं छन्दोभिः ते आच्छादिताः। छन्दोभिः आच्छिन्नान् तान् तत्र राक्षसाः
हन्तुं तत्र न शक्नुवन्। अतस्तावत् यस्माच्छादिता देवाः छन्दोभिः मृत्युभिरवः छन्दसां तेन छन्दस्त्वं ख्यायते वेदवादिभिः इति। अतः देवतानामपि रक्षणं कृतं छन्दोभिः इति कारणात् छन्दसां छन्दस्त्वं वर्तते इति। विशिष्य गायत्री त्रिष्टुप् अनुष्टुप् इति छन्दस्सु तत्र छन्दोत्रयं यत् वर्तते तेन रक्षिताः देवाः इति तावत्। यदा छन्दोभिराच्छन्नान् देवान् मत्स्यानि ओदके नाहि अपश्यत् पुरा मृत्युः अमृतत्वं ततो गताः इति। छन्दसां प्रभावेण तत्र देवताः जलेषु यथा मत्स्यानां तत्र रक्षणं भवति तथा छन्दोभिः यदा एते आच्छिन्नाः तान् तावत् तत्र मृत्युः किमपि कर्तुं न शक्नोति इति कारणेन तत्र एते मृत्योः आत्मरक्षणं कृतवन्तः अमराः जाताः छन्दस्सहायेन इति। उपनिदानसूत्रकारस्य गर्गमहर्षेः वचनमिदं श्लोकद्वयमिदं वेदसंहितासु विद्यमानानां नैकेषां छन्दश्शब्दोत्पत्तिबोधकानाम् उपाख्यानानां स्मारकं भवति। एतत् अत्रोक्तक्रमेण कदाचित् देवाः सर्वेपि मृत्युभयवशात् गायत्र्यादिछन्दोभिः आच्छन्नाः अभूवन्। तथा छन्दः कवचरक्षितान् तान् देवान् मृत्युः जलस्थितान् मत्स्यानिव द्रष्टुं नापारयत्। तेन छन्दसां प्रभावेण देवाः अमृतत्वमपि आपुः इति। तस्मात् छन्दसां छन्दस्त्वं सिद्ध्यति इति च अवगम्यते। अतः इदानीं छन्दस्सु विद्यमानाः विविधप्रभेदाः ये वर्तन्ते तान् ज्ञातुं प्रयत्नं कुर्मः। प्रायशः वयं जानीमः छन्दश्शब्दश्रवणेनैव तत्र आन्ध्रदेशीयाः यदि छन्दश्शब्दं शृण्वन्ति तेषाम् उत्पलमाला चम्पकमाला शार्दूलविक्रीडितं मत्तेभम् इत्यादीनां नामानि तैः स्मर्यन्ते। तथैव जातिछन्दांसि इति तावत् केवल आन्ध्रभाषापरिमितछन्दांसि कानिचन वर्तन्ते। तेषु तेषां दृष्टिः कुत्र प्रसरति इति चेत् कन्दपद्यमिति, सीसपद्यमिति, तेटगीतिरिति, आडवेलदिरिति एवम् एतादृक् तत्र छन्दसामेव नामानि ते स्मरन्ति। ततः अपि अन्यत् किमपि ते न जानन्ति। परन्तु अस्माकं वैदिकछन्दस्शास्त्रे अत्यन्तमहत्त्वपूर्णाः नैके विशेषाः वर्तन्ते। तेषु केषाञ्चन परिचयः अत्र क्रियते। गायत्री उष्णिक् अनुष्टुप् इत्यादीनां नामानि वयं जानीमः। परन्तु तेपि तेषां मूलजातयः अष्टसङ्ख्याकाः वर्तन्ते। अष्टसु छन्दोजातिषु गायत्र्यादि सप्तछन्दसां तत्र विनिवेशनं वर्तते। दैवी इति, आसुरी इति, प्राजापत्या इति, आर्षी इति, आर्ची इति, साम्नी इति, याजुषी इति, ब्राह्मी इति अष्टगणाः वर्तन्ते। अष्टौ जातयः एताः। एतासु अष्टसु जातिषु छन्दोजातिषु नाम दैवी, आसुरी, प्राजापत्या, आर्षी, याजुषी, साम्नी, आर्ची, ब्राह्मी इति। तत्र याजुषी, साम्नी, आर्ची इति यजुर्वेद, सामवेद, ऋग्वेद, ब्रह्मशब्देन अथर्ववेदस्य यद्यपि ग्रहणं वर्तते एतानि नामानि केवलं छन्दोजातीनां नामानि एव न तु तत्तत् वेदीयछन्दसां नामानि। अयं विषयः स्मरणीयः। अत्र दैव्याम्, आसुर्यां, प्राजापत्यायाम्, आर्ष्यां, तथैव याजुष्यां, साम्न्याम्, आर्च्यां, ब्राह्म्यां च एकैकस्मिन् पुनः सप्त छन्दांसि वर्तन्ते। तानि सप्तछन्दांसि कानि इति चेत् गायत्री, उष्णिक्, अनुष्टुप्, बृहति, पङ्क्तिः, त्रिष्टुप्, जगति इति। अतः दैवी गायत्री, दैवी उष्णिक्, दैवी अनुष्टुप्, दैवी बृहति, दैवी पङ्क्तिः, दैवी त्रिष्टुप्, दैवी जगति इति।
दैवीगायत्र्याम् एकैकस्मिन् पादे एकमेव अक्षरं भवति। तत्र विशेषः अपरः अपि, एतानि छन्दांसि सर्वाण्यपि दैवी आसुरी प्राजापत्या याजुषी साम्नि आर्ची ब्राह्मी एतेषु सप्तसु जातिषु एकपात् छन्दांसि। आर्षी छन्दस्सु केवलं तत्र एतानि छन्दांसि चतुष्पात् छन्दांसि भवन्ति। आसुरी जातिं विहाय अवशिष्ट सप्तसु जातिषु एतानि छन्दांसि एकपात् छन्दांसि एव भवन्ति। एकमेव अक्षरं भवति, तत् एकस्मिन् पादे भवति। पादत्रयम् अवशिष्टपादत्रयं नास्ति। तदानीं तत्र छन्दः किम् इति चेत् दैवी गायत्री छन्दः इति वक्तव्यम्। एकस्मिन् पादे केवलम् अक्षरद्वयम् अस्ति चेत् दैवी उष्णिक् इति वक्तव्यम्। एकस्मिन् पादे अक्षरत्रयमस्ति चेत् दैवी अनुष्ठुप् इति वक्तव्यम्। एकस्मिन् पादे अक्षरचतुष्टयमस्ति चेत् दैवी बृहती इति वक्तव्यम्। एकस्मिन् पादे तत्र पञ्चाक्षराणि सन्ति, अवशिष्टपादाः न सन्ति चेत् तदानीं सा दैवी पङ्क्तिः इति। षडक्षराणि सन्ति चेत् दैवी त्रिष्टुप् इति। सप्ताक्षराणि सन्ति चेत् दैवी जगति इति। तावता पर्याप्तं। दैवी जातौ तत्र विद्यमान छन्दसां संख्या केवलं 7 एव इति। अनन्तरम् आसुर्यां तावत् युत्क्रमेण गणनं भवति। आसुरी गायत्र्यां 15 अक्षराणि भवन्ति। आसुरी उष्णिक् छन्दसि 14 अक्षराणि भवन्ति। आसुरी अनुष्ठुभि 13 अक्षराणि भवन्ति। आसुरी बृहत्यां 12 अक्षराणि भवन्ति। आसुरी पङ्क्तौ 11 अक्षराणि भवन्ति। आसुरी त्रिष्टुभि 10 अक्षराणि भवन्ति। आसुरी जगत्यां 9 अक्षराणि भवन्ति। अनन्तरं प्राजापत्या छन्दः। प्राजापत्या छन्दो जातिगत छन्दांसि 7। तत्र प्राजापत्या गायत्री 8 गायत्री। प्राजापत्या उष्णिक् 12 अक्षरा उष्णिक्। प्राजापत्या अनुष्ठुप् तत्र 16 भवति। तथैव प्राजापत्या बृहती 20 अक्षरात्मकं भवति। प्राजापत्या पङ्क्तिः 24 अक्षरात्मकं भवति। प्राजापत्या त्रिष्टुभिः 28 अक्षराणि भवन्ति। प्राजापत्या जगत्यां 32 अक्षराणि भवन्ति। एवं रीत्या तथैव याजुषी साम्नि आर्ची ब्राह्मी इत्यादिषु अपि 7 छन्दांसि वर्तन्ते। तानि छन्दांसि सर्वाण्यपि एकपात् छन्दांसि एव। परन्तु अत्र आर्षी छन्दांसि वर्तन्ते। आर्षी छन्दस्सु तत्र वेदेषु अत्यन्त आसक्तिकरविषयः वर्तते। 26 छन्दांसि वर्तन्ते। अवशिष्ट 7 जातिषु एकैकस्यां तत्र केवलं 7 छन्दांसि सन्ति। परन्तु आसुरी छन्दसि आर्षी छन्दसि तत्र 26 छन्दांसि वर्तन्ते। तेषां नामानि एवं वर्तन्ते: मा, प्रमा, प्रतिमा, उपमा, सम्मा, गायत्री, उष्णिक्, अनुष्टुप्, बृहती, पङ्क्तिः, त्रिष्टुप्, जगति, अतिजगति, शक्वरी, अतिशक्वरी, अष्टि, अत्यष्टि, धृति, अतिधृति, प्रकृतिः, विकृतिः, आकृतिः, संकृतिः, अभिकृतिः, उत्कृतिः इति। अतः एवं रीत्या 26 छन्दांसि वर्तन्ते। पूर्वोक्तक्रमेण आर्षी जातौ विद्यमान छन्दस्सु एकैकस्मिन् पादचतुष्टयं भवति। तत्र आर्षी छन्दसि आर्षी जातौ प्रथमछन्दः भवति मा इति। मा छन्दसि प्रथमपादे एकमक्षरं, द्वितीयपादे तत्र एकमक्षरम्, एवं 4 पादेषु एकैकमक्षरं भवति। अतः 4 पादेषु आहत्य 4 एव अक्षराणि भवन्ति आसुरी मा छन्दसि। आसुरी प्रमायां
प्रतिपादं द्वे द्वे अक्षरे भवतः तथा तावत् अष्टाक्षरात्मकं भवति तत् चतुर्षु पादेषु आहत्य। तथैव आसुरी प्रतिमायां पादचतुष्टये 12 अक्षराणि भवन्ति। एवं रीत्या तावत् मा प्रमा प्रतिमा उपमा सम्मा गायत्री विष्णु अनुष्टु बृहति पंक्ति त्रिष्टुप जगति अतिजगति शक्वरी अतिशक्वरी अष्टि अत्यष्टि धृति अतिधृति प्रकृति आकृति उपकृति संकृति अभिकृति उत्कृति इति तावत् षड्विंशति छन्दांसि भवन्ति। अयं क्रमः केवलम् आर्षी छन्दस्सु मात्रमेव वर्तते। अतः एवं रीत्या तत्र छन्दसां विषयः वर्तते। अत्र आर्षी छन्दस्सु विद्यमानानां पञ्चवर्गाणां नामग्रहणे कश्चन हेतुः वर्तते। तत्र मा प्रमा प्रतिमा उपमा सम्मा इति पञ्चछन्दांसि गायत्री पूर्वछन्दांसि। अतः प्राग्गायत्री छन्दांसि इति एतेषां पञ्चानां नाम वर्तते। अनन्तरं गायत्रीतः तत्र अतिजगतिपर्यन्तं विद्यमान सप्तछन्दांसि यानि वर्तन्ते तेषां बृहच्छन्दांसि इति व्यवहारः। तेषां बृहच्छन्दस्त्वं कथम् इति चेत् सर्वस्मिन् वाङ्मये व्याप्य तिष्ठन्ति इति कारणात् आधिक्येन तेषां संख्याधिक्यं वर्तते। अन्य छन्दसाम् अपेक्षया समग्रे वाङ्मये इति कारणात् तेषां तावत् एवं व्यवहारः अस्ति। अतः गायत्री पूर्वछन्दांसि यानि वर्तन्ते तानि सर्वाण्यपि तावत् प्राग्गायत्री छन्दांसि गायत्रीतः गायत्री उष्णिग् अनुष्टुप् बृहति पङ्क्ति त्रिष्टुप् जगति इति एतानि सप्तछन्दांसि तत्र बृहच्छन्दांसि इति एतेषां व्यवहारः। अनन्तरम् अतिच्छन्दांसि अतिजगतीतः आरभ्य अतिधृतिपर्यन्तमपि विद्यमानेषु छन्दस्सु अतिशब्दः वर्तते इति अतिशब्दप्रयोगवशात् एतेषां सप्तछन्दसाम् अतिच्छन्दांसि इति प्रयोगः। अतिजगति शक्वरि अतिशक्वरि अष्टि अत्यष्टि धृति अतिधृतिः इति एतेषां सप्तछन्दसाम् अतिच्छन्दांसि। अनन्तरं तावत् कृतिच्छन्दांसि इति वर्तते। कृतिः प्रकृतिः आकृतिः विकृतिः संकृतिः अभिकृतिः उत्कृतिः इति सप्तछन्दांसि। एतेषां तावत् तत्र एतेषां सप्तछन्दानां छन्दसां कृतिच्छन्दांसि इति व्यवहारः। अनेन क्रमेण अस्माकं तत्र वैदिकछन्दसां विषये संक्षिप्तपरिचयः कृतः अस्ति। वैदिकछन्दसां विषये इतोपि नैके ज्ञेयाः अंशाः विशेषाः सन्ति, परन्तु लौकिकछन्दसां विषये अस्माभिः ज्ञेयाः नैके विषयाः सन्ति इति कारणात् अवशिष्टांशाः सर्वेपि त्यज्यन्ते। इदानीं वैदिकछन्दसां विषये तत्र ऋक्प्रात्स्याख्ये सौनकेन कात्यायन सर्वानिक्रमण्याः वेदार्थदीपिका इति व्याख्याने षड्गुरुशिष्येण अन्यैः नैके विषयाः प्रोक्ताः, परन्तु ते विषयाः सर्वेपि इदानीं तावत् यदि तेषां परामर्शः क्रियते चेत् लौकिकछन्दसां विषये ज्ञेयाः ये विषयाः सन्ति तेषां विषये तत्र अज्ञेयाः बहवः अवशिष्टाः भवन्ति इति कारणात् वैदिकछन्दसां विषये अत्र स्थाप्यते अस्माभिः। विशिष्य तत्र वैदिकछन्दस्सु गायत्री छन्दः वर्तते। तत्र प्रयोजनमनुसृत्य गायत्री छन्दस्सु केवलं तत्र बहवः तत्र अवान्तरप्रभेदाः अपि सन्ति। गायत्री छन्दसि निचृद् इति भुरिक् इति विराट् इति स्वराट् इति तथैव वाराही गायत्री इति नागी गायत्री इति पिपीलिका मध्या इति यवमध्या इति तत्र नैकविधभेदाः सन्ति। तथैव नैकविधभेदाः अत्र सन्ति। तान् सर्वानपि वयम् इदानीं तत्र ज्ञातुं न शक्नुमः, यतः तत्र कालाभावात्। परन्तु ये छन्दाः यानि छन्दांसि तत्र वैदिकेषु आर्षी जातिगतानि छन्दांसि वर्तन्ते तानि
लौकिकछन्दसां तावत् तत्र जातिरूपेण गण्यन्ते। अत्र एकः विशेषः। लौकिकछन्दस्सु पूर्वोक्तक्रमेण अक्षरपरिमाणमाधारीकृत्य गण्यन्ते वैदिकछन्दांसि, परन्तु अत्र लौकिकछन्दांसि तावत् न तु केवलम् अक्षरपरिमाणमात्रेण अक्षरैः साकं गणविभागः अपि वर्तते। तत्र गणविभागेन साकं तत्र मात्राविभागः अपि कदाचित् क्रियते। यत्र मात्राविभागः क्रियते तत्र मात्राछन्दांसि, यत्र गणरूपेण विभागं कृत्वा अक्षरत्रयम् एकैकगणरूपेण तावत् तत्र गण्यन्ते इति कारणात् गणच्छन्दांसि इति तेषां व्यवहारः अस्ति। यत्र गणविभागः वर्तते तत्र पुनः समवृत्ताः, विषमवृत्ताः, अर्धसमवृत्ताः इति त्रिधा विभागः अपि वर्तते। अतः समवृत्तानाम्, अर्धसमवृत्तानां, विषमवृत्तानाम् एतेषां सर्वेषामपि 26 प्रधानजातिषु अन्तर्गतत्वं कथ्यते तत्र लौकिकछन्दस्शास्त्रग्रन्थेषु। तत्रोक्तक्रमेण पूर्वम् आर्षी छन्दस्सु विद्यमान 26 प्रकाराः ये वर्तन्ते, तेषु प्राग्गायत्री छन्दांसि 5 यानि वर्तन्ते, मा, प्रमा, प्रतिमा, उपमा, सम्मा इति। तेषां तु पुनर्व्यवहारः वर्तते। लौकिकछन्दो जातिषु एतेषाम् अग्रिमत्वं गण्यते। अत्र एतेषां पुनर्नामकरणं कृतमस्ति। मा, प्रमा, उपमा, सम्मा, गायत्री, गायत्रीपर्यन्तमेव मा, प्रमा, उपमा, सम्मा इति तावत् यानि वर्तन्ते। अत्र उक्ता, अत्युक्ता, मध्या, प्रतिष्ठा, सुप्रतिष्ठा इति पुनर्नामकरणं कृतम्। एतानि 5 प्राग्गायत्री छन्दांसि। अनन्तरं गायत्रीतः आरभ्य जगतीपर्यन्तं तथैव सन्ति। गायत्री, उष्णिग्, अनुष्टुप्, बृहति, पङ्क्ति, त्रिष्टुप्, जगति तावत्पर्यन्तम्। अनन्तरम् अतिच्छन्दांसि 7 तथैव वर्तन्ते। अतिजगति, शक्वरी, अतिशक्वरी, अष्टि, अत्यष्टि, धृति, अतिधृतिः। तथैव कृतिच्छन्दांसि कृतिः, प्रकृतिः, आकृतिः, विकृतिः, संकृतिः, अभिकृतिः, उत्कृतिः इति तावत् 7 छन्दांसि तथैव सन्ति। एते 26 छन्दो जातयः वर्तन्ते। तत्र पुनः वयं गणनं कुर्मश्चेत् तत्र उत्तरोत्तर छन्दो जातिगतानां छन्दसां संख्या ततः पूर्वतने तावत् जातिगणे विद्यमानछन्दसां संख्यापेक्षया तत्र द्विगुणितं भवति। कथमिति चेत् उक्ता इति छन्दसि केवलम् एकाक्षरछन्दः इति कारणात् छन्दो वृत्तद्वयस्य तावत् सम्भवः भवति। गुरुर्वा लघुर्वा, गुरुलघुनिर्देशविषये वयम् अग्रे ज्ञास्यामः। परन्तु गुरुर्वा लघुर्वा तत्र प्रतिपादम् एकः लघुः तथा तावत् एकं वृत्तं, प्रतिपादम् एकः गुरुः तथा तावत् एकं वृत्तम्। अतः उक्ता इति जातिगतवृत्ते 2। अनन्तरम् अत्युक्तायां 4, तथैव मध्यमा इति या वर्तते तस्याम् 8 वृत्तानि वर्तन्ते। तथैव प्रतिष्ठायां 16, सुप्रतिष्ठायां 32, तथैव गायत्र्यां 64 वृत्तानि वर्तन्ते। तथैव उष्णिगतानि 28,100 वृत्तानि सन्ति। ततः परं 57,200 प्रभेदाः वर्तन्ते अनुष्टुभिः। लोके एकस्यैव अनुष्टुभः तत्र परिज्ञानम् अस्माकं वर्तते, परन्तु 57,200 अनुष्टुप् प्रभेदाः अस्माकं लौकिकछन्दस्सु वर्तन्ते। अतः तेषां तत्र परिचयं वयं न प्राप्तवन्तः। कदाचित् केषुचित् ग्रन्थेषु तत्र कानिचन उदाहरणानि वयं द्रष्टुं शक्नुमः, परन्तु प्रायशः अस्माकं परिज्ञानम् अपेक्षया तत्र यदि वयं पश्यामः एकमेव। तदपि यद्यपि गणछन्दस्सु वर्तते तत्र लोकप्रसिद्धलक्षणम् एवं वर्तते, तस्य
पंचमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः षष्ठं गुरुविजानीयात् एतत् श्लोकस्य लक्षणम् एतदेव लोकप्रसिद्धं तत्र लक्षणम् अनुष्टुभः परन्तु अनुष्टुभिः तत्र नैकविधप्रभेदाः वर्तन्ते तेषां प्रभेदानां संख्या भवति 55,200 प्रभेदाः यस्य मुखे प्रियवाणी चेतसि सज्जनता च चित्रपदापि च लक्ष्मीः तं पुरुषं न जहाति इति अनुष्टुप् प्रयोगः अस्य वृत्तस्य नाम भवति चित्रपदा इति उदाहरणे अपि चित्रपदा इति प्रयोगः वृत्तनामरूपेण न प्रयुक्तः परन्तु अर्थान्तरे प्रयुक्तः अतः मुद्रालङ्कारः इति व्यवह्रियते अतः इमं क्रमम् अनुसृत्य यस्य मुखे प्रियवाणी अष्टावक्षराणि चेतसि सज्जनता च पुनः अष्टावक्षराणि चित्रपदापि च लक्ष्मीः लक्ष्मीदेव्याः एकः व्यवहारः वर्तते चित्रपदा सा इति तं पुरुषं न जहाति अतः सा तत्र तं पुरुषं यस्य मुखे प्रियवाणी वर्तते यस्य चेतसि सज्जनता वर्तते तं पुरुषं लक्ष्मीः न जहाति न त्यजति यद्यपि लक्ष्मीदेव्याः प्रसिद्धं नाम वर्तते चित्रपदा इति तथापि तं पुरुषं एषा न जहाति इति अत्युत्तमसुभाषितमिदं लोके सर्वैरपि तत्र अस्माभिः तत् परम आदरणीय उपदेशरूपेण गृहीतुं शक्यते तादृक् उपदेशः अयम् अतः यस्य मुखे प्रियवाणी चेतसि सज्जनता च चित्रपदापि च लक्ष्मीः तं पुरुषं न जहाति इति एतदपि अनुष्टुप्-भेदेषु अन्यतमप्रयोगः अतः एतादृक् अनुष्टुप्-प्रयोगाः 55,200 प्रयोगाः सन्ति अस्माकम् एवमेव तत्र बृहत्यां तावत् 12,500 प्रयोगाः प्रभेदाः सन्ति पङ्क्तौ तावत् तत्र 24 अधिक तत्र 1,000 प्रभेदाः सन्ति एवं गणनं कुर्मश्चेत् उत्कृतिपर्यन्तं गणनं कृत्वा मा उक्तातः उत्कृतिपर्यन्तं विद्यमानानां सर्वेषां समवृत्तानां गणनं न तु विषमवृत्तानां न तु अर्धसमवृत्तानां तेषां संख्या अन्यथा वर्तते परन्तु समवृत्तानां यदि गणनं क्रियते अस्माभिः 13,40,70,000,000,626,700 वृत्तानि वर्तन्ते अतः 13,40,70,000,700 वृत्तानि एवं तत्र एतावन्ति वृत्तानि वर्तन्ते यथा अस्माकं रिजर्व् ब्याङ्क् वित्तकोशे बहुधनं वर्तते सर्वं धनम् अस्माकं हस्तगतं नास्ति अस्माकं शक्तिम् अनुसृत्य एव अस्माकं धनं भवति तद्वत् यद्यपि वृत्तानि एतावन्ति सन्ति केवलं समवृत्तानि विषमवृत्तानां विषये तथैव अर्थसमवृत्तानां विषये अस्माभिः किमपि न कथ्यते परन्तु केवलं समवृत्तानां विषये यदि स्मर्यते अस्माभिः 13,40,70,700 वृत्तानि वर्तन्ते एतेषु वृत्तेषु अस्माभिः ज्ञातानि वृत्तानि कति इति चेत् तत्र समग्रे लौकिकसाहित्ये प्रयुज्यमानानां वृत्तानां गणनमिति क्रियते 50 वृत्तान्यपि बहुज्ञातानि न सन्ति केचन अतिविरलाः महापुरुषाः शङ्करभगवत्पादसदृशाः तयेव तत्र अधिकाधिकं वृत्तानां विनियोगं कृतवन्तः अन्ये सर्वेपि तावत् 5 वृत्तानां 10 वृत्तानां 20 वृत्तानां 50 वृत्तानाम् अधिकाधिकं तावदेव प्रयोगः तैः कृतः अतः एवं रीत्या एतावन्ति वृत्तानि वर्तन्ते इति अस्माभिः ज्ञातुं शक्यते अतः अत्र एतेषां वृत्तानां गणनार्थम् अस्माकं पूर्वजाः गणितशास्त्रस्य विज्ञानप्रयोगमपि कृतवन्तः
आधुनिककाले इदानीम् अस्माभिः दर्शयितुं न शक्यते, परन्तु आधुनिककाले पास्कल् ट्रयाङ्गल् इति 17शताब्दे तत्र पास्कल् महाशयेन यः प्रयोगः कृतः, तस्य प्रयोगस्य तावत् वर्णमेरुः इति तत्र अस्माकं प्राचीन आचार्येषु पिङ्गळनागेन वेदाङ्गच्छन्दसः तत्र कर्ता पिङ्गळनागः इति तावत् प्रसिद्धिः वर्तते। तस्य पिङ्गळनागस्य छन्दश्शास्त्रे वर्णमेरुः इति कश्चन प्रयोगः अस्ति। तस्य प्रयोगस्य तावत् ख्यातिं तत्र प्रसारितवान् दशसु दिक्षु तत्र हलायुधः। हलायुधस्य व्याख्याने पिङ्गळनागस्य छन्दश्शास्त्रग्रन्थे च वर्णमेरु इति प्रयोगः वर्तते। वर्णमेरु आकृतिं वा अत्र वर्तन्ते, पश्यन्तु। वर्णमेरोः आकृतिः या वर्तते सा वर्णमेरुः तथैव तत्र पास्कल् ट्रयाङ्गिल् वर्णमेरुः, एतयोः द्वयोः तावत् यदि परिचयं स्वीकुर्मः तत्र एतद् द्वयमपि समरूपकं वर्तते। अतः अत्र मया उक्तक्रमेण तत्र लौकिकछन्दश्शास्त्रे गणच्छन्दः मात्राछन्दः इति द्विधा वर्तते। तत्र लौकिकछन्दश्शास्त्रे तत्र विद्यमान गणच्छन्दांसि मात्राछन्दांसि तत्र भेदः वर्तते। लोके गणच्छन्दसां बहु प्रसिद्धिः वर्तते, तथैव मात्राछन्दसामपि प्रयोगः स्तोत्रेषु आधिक्येन वर्तते। अतः मात्राछन्दसां विषये अनन्तरं वयं ज्ञातुं प्रयत्नं कुर्मः। गुर्वक्षरनिर्णयः तत्र वर्तते। तत्र दीर्घाक्षराणि तत्र रा मा हा ते इति यानि वर्तन्ते तानि सर्वाण्यपि तावत् तत्र दीर्घाक्षराणि भवन्ति। द्विताक्षरपूर्वकं चित्तं दिग्गजः इत्यादिषु, संयुक्ताक्षरपूर्वाक्षरं वक्रः चर्या इत्यादिषु अनुस्वारसहितवर्णाः ये वर्तन्ते रं किं हुम् इत्यादयः, विसर्गसहिताः वर्णाः ये वर्तन्ते कः इत्यादयः, अतः एवं रीत्या न दृश्यते यद्यपि परिवर्तितं तथापि तावत्। अतः तत्र दीर्घाक्षराणि रा मा हा ते इत्यादीनि गुर्वक्षराणि भवन्ति। द्विताक्षरपूर्वाक्षरं चित्तं दिग्गजः इत्यादिकं तत्र द्वित्वतकारस्य तावत् पूर्वाक्षरं चि यत् वर्तते तद् गुरुः, दिग्गजः इत्यत्र दि गुरुः भवति। एवं रीत्या अतः तत्र दीर्घाक्षराणि, द्वित्वाक्षरपूर्वाक्षरं, संयुक्ताक्षरपूर्वाक्षरं तथैव अनुस्वारसहितवर्णः, एते सर्वेपि तावत् तत्र विसर्गसहितवर्णः, हल् सहितवर्णः, तत् दिक् इत्यादिषु, वन्दे इत्यत्र वम् इत्यादयः एते सर्वेपि तावत् तत्र प्रायशः गुर्वक्षराणि इति कथ्यन्ते। तथैव ह्रस्वाक्षराणि कानि इति चेत् सर्वे ह्रस्वाक्षराणि, सर्वे ह्रस्वाचसहिताः हलश्च तत्र ह्रस्वाः भवन्ति। सर्वे गुर्वक्षरेतरवर्णाः आ इ उ कि मा तु इत्यादयः एते सर्वेपि तावत् तत्र लघ्वक्षराणि एव इति कथ्यन्ते। अत्र एतेषां गणानां कथमिति चेत् कश्चन विशेषः वर्तते। अस्माकं पिङ्गळनागछन्दश्शास्त्रे सर्वप्रथमतया गणविभागः कृतः। कदाचित् गणितशास्त्रसभायां कैश्चित् वैज्ञानिकैः प्रश्नः कृतः। यमाताराजभानसलगम् इति प्रयोगः यः वर्तते तस्य कर्ता कः? सः तावत् न तु सामान्यः, अत्यन्तमहापुरुषः भवेत् इति। परन्तु यमाताराजभानसलगम् इत्यस्य मूलसूत्रं यत् वर्तते तस्य प्रवर्तकः भवति पिङ्गळनागः। पिङ्गळनागेन यरत भजस मन लग इति तावत्
दश अक्षरेषु समग्रस्य लौकिकवाङ्मयस्य तावत् प्राणभूताः अंशाः तत्र निक्षिप्ताः सन्ति। तेन कथितप्रकारेण यरत इत्यत्र यदि वयं स्वीकुर्मः, गणे अक्षरत्रयं भवति। प्रतिगणं तत्र यदि वयं पश्यामः, यस्मिन् गणे प्रथमाक्षरं लघुर्भवति तथैव अवशिष्ट अक्षरद्वयं गुरुः भवतः तत्र सः यगणः इति। तथैव उभयतः गुर्वक्षरे स्तः मध्ये लघ्वक्षरमस्ति चेत् रगणः इति। आदौ गुरुद्वयम् अन्ते लघ्वक्षरं भवति चेत् तगणम् इति। एवमेव भजस इत्यत्र आदिगुरुगणः भवति भगणः भवति, मध्यगुरुगणः भवति जगणः, अन्त्यगुरुगणः भवति सगणः, सर्वगुरुगणः भवति मगणः, सर्वलघुगणः भवति नगणः। यरत भजस म न। अनन्तरं लग, ला इत्यनेन लघुः स्वीक्रियते, गु इत्यनेन गुरुः स्वीक्रियते। एवं रीत्या तावत् तत्र एते गणाः तत्र प्रदर्शिताः सन्ति। अतः एवं रीत्या तत्र एतेषां गणानां पूर्वोक्तक्रमेण उक्ता अत्युक्ता मध्या प्रतिष्ठा सुप्रतिष्ठा गायत्री उष्णिगनुष्टु बृहति पंक्ति त्रिष्टुप् जगति अतिजगति शक्वरी अतिशक्वरी अष्टि अत्यष्टि धृति अतिधृति प्रकृति आकृति विकृति संकृति अभिकृति उत्कृतिः इति तत्र एते भेदाः सन्ति। इदानीम् अत्र कथम् एतेषां प्रयोगः भवितुमर्हति इत्यत्र संक्षेपेण वयं तत्र लौकिकछन्दश्शास्त्रे विद्यमानानां केषाञ्चन प्रसिद्धानां तावत् वृत्तानां तत्र पठनशैलीं श्रुत्वा अस्माभिः तत्र वृत्तमिदम् अस्मिन् वृत्ते वर्तते, श्लोकः अयम् अस्मिन् वृत्ते निबद्धः इति ज्ञातुं शक्यते। प्रमाणिका इति एकवृत्तं वर्तते। प्रमाणिका जरौ लगौ इति प्रयोगः। तदनुसारं पुनातु भक्तिरच्युत सदाच्युताङ्घ्रिपद्मयोः श्रुतिस्मृतिप्रमाणिका भवायुरासितारका इति। पुनातु भक्तिरच्युत सदाच्युताङ्घ्रिपद्मयोः श्रुतिस्मृतिप्रमाणिका भवायुरासितारका इति। पञ्चचामरवृत्तस्य मूलं प्रमाणिकावृत्तमिदं। पञ्चचामरवृत्तं द्विगुणितं भवति प्रमाणिकावृत्तस्य। अतस्तावत् प्रमाणिकावृत्ते तत्र गणानां तत्र संख्याक्रमः अयं वर्तते। तथैव माणवकावृत्तं भात्तलगा माणवकम् इति। एतदपि अनुष्ठुप् छन्दसि अयं प्रयोगः। चञ्चलचूडं चपलैः वत्सकुलैः केलिपुरं ध्यायसखे स्मेरमुखं नन्दसुतं माणवकम् इति। पठनवेलायामेव तत्र श्लोकः अयं तत्र माणवकावृत्ते निर्मितम् इति ज्ञातुं शक्यते। चञ्चलचूडं चपलैः वत्सकुलैः केलिपरं ध्यायसखे स्मेरमुखं नन्दसुतं माणवकम् इति। अनन्तरं विद्युन्मालावृत्तम् इति। मोमो गोगो विद्युन्माला इति। नाम सर्वगुरुवृत्तमिदं। मगणः इति षडक्षरपर्यन्तं, सप्तमाक्षरं गुरुः, अष्टमाक्षरमपि गुरुः भवति चेत् विद्युन्मालावृत्तमिति कथ्यते। तत्रोक्तक्रमेण पादेषु चतुर्ष्वपि सर्वाण्यक्षराणि गुरुवक्षराण्येव भवन्ति। वासो वल्ली विद्युन्माला बरह श्रेणी चक्रश्चापः यस्मिन्नास्तान्तापोच्छित्यै गोमध्यस्थः कृष्णां भेदः
वासो वल्ली विद्युन्माला बरह श्रेणी शक्रश्चापः यस्मिन्नास्तां तापोच्छित्यै गोमध्यस्थः कृष्णाम्भोदः गोमध्यस्थः कृष्णाम्भोदः इति पठनवेलायां तत्र विद्यमानगुरवः ये वर्तन्ते तान् सर्वान् श्रुत्वा अस्माभिः ज्ञातुं शक्यते एतत् तत्र विद्युन्मालावृत्तम् इति। अनन्तरम् इन्द्रवज्र स्यादिन्द्रवज्रा यदितौ जगौगः इति। तगणद्वयं जगणः अनन्तरं गुरुद्वयं पादे वर्तते चेत् इन्द्रवज्रा इति कथ्यते। गोष्ठे गिरिं सव्यकरेण धृत्वा वृष्टेन्द्रवज्रा हतिमुक्तवृष्टौ यो गोकुलं गोपकुलं च सुस्थं चक्रे स नो रक्षतु चक्रपाणिः इति इन्द्रवज्रावृत्तस्य उदाहरणं वर्तते। उपेन्द्रवज्रा इति अनन्तरम् एकः वृत्तविशेषः वर्तते। उपेन्द्रवज्रा जतजास्ततो गौ इति प्रयोगः। उपेन्द्रवज्रादि मणिच्छटाभिः विभूषणानां छुरितं वपुस्ते स्मरानि गोपीभिः उपास्यमानं सुरद्रुमूले मणिमण्डपस्थम् इति उपजातिः अयम्। अत्र अनन्तरोदीरितलक्ष्मभाजौ पादौ यदीया उपजातजातयस्ताः इत्थं किलान्यास्वतिमिश्रितासु वदन्ति जातिष्विदमेव नाम इति। अत्र जगण तगण जगण तत्र गुरुद्वयम् एवं वर्तते। अतः तत्र उपजातिविषयः। इन्द्रवंश इति वर्तते। एतस्य तत्र इन्द्रवंशावृत्ते इत्थं रथस्वेभनिषादिनां प्रग्रे गजो नृपाणामधतोरणाद् बहिः प्रस्थानकालक्षम वेशकल्पा कृतक्षणक्षेपमुदैच्छताच्युतम् इति। तत्र प्रतिपादं 12 अक्षराणि भवन्ति। अतः दोधकं वर्तते। दोधकमिच्छति भत्रितयाद्गौ भगणत्रयानन्तरं गुरुद्वयं वर्तते चेत् दोधकवृत्तम् इति कथ्यते। तत् रथोद्धता नराविहरधोत्ततालगौ इति। तत्र रगणम् अनन्तरं नगणम् अनन्तरं पुनः नगणम् अनन्तरं लघुः गुरुः वर्तते चेत् तत्र रथोद्धता इति। राधिका दधिविलोडनास्थिता कृष्णवेणुनिनदैरथोत्तदा यामुनं तटनिकुञ्जमञ्जसा सा जगाम सलिलाहृतिच्छलात् इति। अनन्तरं शालिनीवृत्तं वर्तते। एतत् अत्र 11 अक्षरवृत्तमेव इदमपि। अत्र शालिन्युक्तां तौतगौ गोब्धिलोकैः इति। शालिन्युक्तां तौतगौ गोब्धिलोकैः। अत्र आरभ्य विशेषः एकः अस्ति। एतावत्पर्यन्तं यतिरहितप्रयोगाः, इतः परं यतिप्रयोगः अपि वर्तते। यतिर्विच्छेदसंज्ञकः इति सूत्रं। तत् सूत्रमनुसृत्य यत्र यत्र स्थगनाय अवकाशः अस्ति तत्र यतिरस्ति इति ज्ञातुं शक्यते। तत्रक्रमेण शालिन्युक्तां तौतगौ गोब्धिलोकैः शालिनीवृत्ते मगणम् अनन्तरं तगणम् अनन्तरं तगणं च विनियुज्य ततः गुरुद्वयं प्रयुज्यते। अतः अन्धोहन्ति ज्ञानवृद्धिं विधत्ते धर्मे दत्ते काममर्थं च सूते मुक्तिं दत्ते सर्वदोपास्यमाना पुंसां श्रद्धा शालिनी विष्णुभक्ति। गेहे गेहे जङ्गमा हेमवल्ली वल्यां वल्यां पार्वणश्चन्द्रबिम्बः बिम्बे बिम्बे कोकिलानां विरावः रावे रावे जायते पञ्चबाणः इति मुक्तपदग्रस्तप्रयोगः अपि अत्र सुन्दरतर विधिना तत्र प्रयुक्तः अस्ति कविभिः। मार्गे मार्गे निर्मलं ब्रह्मवृन्दं वृन्दे वृन्दे तत्त्वचिन्तानुवादः वादे वादे जायते तत्त्वबोधः बोधे बोधे भासते चन्द्रचूडः इति प्रयोगः। अत्रापि मार्गे मार्गे निर्मलं ब्रह्मवृन्दं
इति प्रयोगः। तत्र वृन्दमिति पादान्ते वर्तते, तत् स्वीकृत्य द्वितीयपादे वृन्दे वृन्दे तत्त्वचिन्तानुवादः इति समाप्तिः। तत्र वादशब्दं स्वीकृत्य वादे वादे जायते तत्त्वबोधः इति प्रयोगः। बाधशब्दं स्वीकृत्य बोधः इति पदं स्वीकृत्य बोधे बोधे जायते चन्द्रचूडः इति प्रयोगः अस्ति। अतः एवं रीत्या तत्र विविध छन्दस्सु अत्यन्त मधुरछन्दस्सु मधुरवृत्तेषु तत्र लौकिकवृत्तेषु विद्यमानेषु मधुरतरेषु वृत्तेषु अयम् अन्यतमः भवति। अतः एवं रीत्या इन्द्रवंशादि वृत्तानि बहूनि वर्तन्ते। ततः परं तोटकं वर्तते। तोटकवृत्तं तावत् तत्र अत्यन्तप्रसिद्धवृत्तमिदम्। अत्र उक्तक्रमेण तत्र सगणचतुष्टयं वर्तते प्रतिपादं। तथा तावत् पादचतुष्टये तत्र षोडश सगणानां विनियोगः वर्तते। यमुनातटमच्युत केलिका कला लसदङ्घ्रिसरोरु असङ्घरुचिं मुदितोटकलरपनेतुमध यदि चेच्छसि जन्म निजसफलम् इति प्रयोगः अस्ति। अनन्तरं तावत् भुजङ्गप्रयातं भवेद्यैश्चतुर्भिः इति यगणचतुष्टयं वर्तते प्रतिपादं चेत् भुजङ्गप्रयातम् इति कथ्यते। तत्रोक्तक्रमेण किरीटे निशीशो ललाटे हुताशो भुजे भोगिराजः गले कालिमा च महादेव तुल्यं परं दैवमन्यं न जाने न जाने न जाने न जाने इति प्रयुज्यते। किरीटे निशीशो ललाटे हुताशो भुजे भोगिराजः गले कालिमा च महादेव तुल्यं परं दैवमन्यं न जाने न जाने न जाने न जाने इति अत्यन्त तत्र सुलभप्रयोगः। यदि भुजङ्गप्रयातस्य तावत् उदाहरणं ददाति इति चेत् न जाने न जाने न जाने न जाने इति दातुं शक्यते। अत्र लययुक्तवृत्तमिदम्, अतः गातुमपि योग्यम्, अतिसुन्दरं वृत्तमिदम्। अतस्तावत् एतादृक्वृत्तानि बहूनि वर्तन्ते। एतेषु अग्रे यदि वयं गच्छामः मन्दाक्रान्तवृत्तम् इति तावत् मन्दाक्रान्तवृत्ते तावत् तत्र मन्दाक्रान्ता जलधिषडगैर्मोभनौ तौ गुरु चेत् इति प्रयोगः। तथैव अत्र अभ्यन्तरे तावत् वसन्ततिलका वर्तते। उट्टा वसन्ततिलका तभजाजगौगः इति लोकप्रसिद्धश्लोकः वर्तते भर्तृहरसुभाषितेषु। यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशिष्यति काचिदकन्या धिक्ताञ्च तञ्च मदनञ्च इमां च मां च इति तावत्। वसन्ततिलकावृत्ते प्रायशः शतशः श्लोकाः सन्ति, सहस्रशः श्लोकाः सन्ति। सर्वाणि स्तोत्राणि वसन्ततिलकावृत्ते एव विद्यन्ते। अतः तादृक् सौन्दर्यमस्ति वसन्ततिलकावृत्ते। अतः तत्र यां चिन्तयामि सततं मयि सा विरक्ता साप्यन्यमिच्छति जनं स जनोऽन्यसक्तः अस्मत्कृते च परिशिष्यति काचिदकन्या धिक्तां च तं च मदनं च इमां च मां च इति। अतः तादृक्श्लोकाः सन्ति। अनन्तरं तावत् मालिनीवृत्तं ननमययुतेयं मालिनी भोगिलोकैः इति तावत्। मृगमदकृतचर्चा पीतकौशेयवास रुचिरशिखि शिखण्डा बद्धदम्मिल्लपाशा अनृजुनिहितमंसे वंशमुक्पाणयन्ती धृतमधुरिपुलीला मालिनी पातु राधा इति एकः प्रयोगः वर्तते। अतः तादृक् प्रयोगाः तत्र मालिनीवृत्ते प्रायशः तत्र सहस्रशः प्रयोगाः सन्ति संस्कृतसाहित्ये। अतः मालिनीवृत्तस्य विषयेपि जनप्रीतिः वर्तते। अनन्तरं पृथ्वीवृत्तं तत्र जसौ जसयला वसुग्रहयतिश्च पृथ्वी गुरुः इति। अतः तादृक् प्रयोगाः तत्र स्तोत्रेषु बहुत्र पृथ्वीवृत्तस्य प्रयोगाः अपि
सन्ति। अतः अनन्तरं मन्दाक्रान्ता वृत्तं। मन्दाक्रान्ता जलधिषडगैर्मोभनौतौ गुरु चेत् जलधिषट् अगैः यतिः। नाम प्रथम अक्षरचतुष्टयानन्तरं विरामः, ततः षडक्षराणाम् अनन्तरं विरामः, अनन्तरम् अगैः नाम सप्ताक्षराणाम् अनन्तरं विरामः। नाम तत्र पादे प्रतिपादं 17 अक्षराणि भवन्ति। अक्षरचतुष्टय अनन्तरं ततः षडक्षराणाम् अनन्तरं ततः पादान्ते सप्ताक्षराणाम् अनन्तरं यतिः भवति। अतः तत्र कश्चित् कान्ता विरह गुरुणा स्वाधिकारात् प्रमत्तः शापेनास्तङ्गमितमहिमा वर्षभोग्येण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिर्याश्रमेषु इति तत्र प्रयोगः क्रियते। अतः एवं रीत्या अत्यन्तमधुरतरप्रयोगेषु अयम् एकः। एवमेव शार्दूलविक्रीडितवृत्तमेकमस्ति। शार्दूलविक्रीडितं पश्यामश्चेत् शार्दूलविक्रीडिते सूर्यास्वैर्मसजस्ततः स गुरुवः शार्दूलविक्रीडितम् इति 19 अक्षरपादात्मकं वृत्तमिदं। प्रतिपादं 19 अक्षराणि भवन्ति। प्रथमपादे तत्र 12 अक्षराणाम् अनन्तरं यतिः भवति, विरामः केवलम्, अनन्तरं स्वल्पविरामानन्तरं पुनः सप्ताक्षराणि। अतः सूर्यास्वैर्मसजस्ततः स गुरुवः शार्दूलविक्रीडितम् इति तावत् शार्दूलविक्रीडिते विद्यमानानां श्लोकानां सर्वेषामपि पठनम् अनेन क्रमेण कर्तुं शक्यते। अनन्तरम् अन्यः वृत्तविशेषः वर्तते सरग्धरावृत्तं। सरग्धरावृत्ते तावत् तत्र 21 अक्षरात्मकपादाः वर्तन्ते। प्रतिपादं 21 अक्षराणि भवन्ति। म्रभ्नैर्याणान्तरेण त्रिमुनियतीता सरग्धरा कीर्तितेयम् इति तावत्। नाम मरभ न या इति तत्र गणाः भवन्ति। तत्र विद्यमानक्रमेण प्राचीभागे सरागे धरणिविरहणि क्रान्तमुद्रे समुद्रे निद्राळौ नीरजाळौ द्रुतमुदिकुमुदे कोकलोके सशोके आकाशे आशावकाशे प्रथमसि जीविते निर्विकारे चकोरे कन्दर्पे नल्पदर्पे विकिरति किरणान् सार्वरी सार्वभौमः इति तावत् एकः चन्द्रोदयवर्णनविषये तावत् श्रद्धरावृत्तं स्वीकृतमस्ति। तथैव तत्र अस्माकं क्षेमेन्द्रविरचितग्रन्थेषु सुवृत्ततिलकमस्ति। सुवृत्ततिलके छन्दसां केवलं सौन्दर्यार्थं विनियोगः एव नैव, रसानुगुण्यविनियोगः अपि भवति छन्दसां। तेन तत्र काव्यस्य सौन्दर्यं तत्र वर्धितं भवति, तत्र द्विगुणीकृतं भवति। अतः छन्दसां विनिवेशनं यथेच्छया नैव क्रियते, परन्तु रसानुगुणविनिवेशनं भवेत् इति तावत् तत्र औचित्य तत्र निरूपणावसरे सुवृत्ततिलकमिति ग्रन्थे तत्र क्षेमेन्द्रेण औचित्यविचारचर्चायाः कर्ता एव क्षेमेन्द्रः। तेन अत्यन्तमधुरकविः, तेन तावत् तत्र प्रयोगः कृतः। एवं रीत्या प्रायशः 200 छन्दसां पठनं कर्तुं शक्यते अस्माभिः, परन्तु समयस्यापि तत्र नियतिः वर्तते इति कारणात् केषाञ्चन एव उदाहरणानां परिचयः कृतः अस्ति अत्र। इतोपि कदाचित् केवलं तत्र वृत्तानां पठनं कथं करणीयमित्यत्र अस्माभिः काचित् कक्षा स्वीकर्तुं शक्यते तस्तावत्। अतः एतावत्पर्यन्तमपि मम कृते महत्त्वपूर्णम् इमम् अवकाशं दत्तवद्भ्यः तत्र अस्माकं संस्कृतभारती निर्वाहकेभ्यः कार्यकर्तृभ्यः अन्येभ्यः ज्येष्ठेभ्यः सर्वेभ्यः अपि धन्यवादान् प्रणामान् वितीर्य विरमामि विस्तरामि। नमो नमः।